व्याकरण विषयक शास्त्रीय प्रतिष्ठा प्रथम खंड द्वितीय खंड। प्रतिज्ञायते इति प्रतिज्ञा अस्मिन् विषये अद्य सत्यग्राहक व्याकरण सत्वाच्छक्त्यव तदर्थ बोध संभवे लक्षणाश्रयणम क्लेश इति भाव। तो स्वप्रयोजनम इति अत्र प्रयोजन विषयक स्वः कथितम्। अत्र इति मुख्य पक्षे उभयमिदमनुबन्धे एकान्ता अनेकान्ता इति किमत्र न्याज्यम्। एकान्ता इत्येवेति भाष्येन एकांत पक्षे सेवानुबंध विषय मुख्यत्व बोधनात् तथा च अस्मिन् विषये शास्त्रकारेण पूर्वमेव सूचितम्। यत् मुख्य अभ्याम अर्थः इति संबंधे विषये तथा च उभयत्रयापि उभय प्रत्याहारयो एकत्रेव ग्रहणम् यथा त्रिभ्यः आदिवर्णेभ्यः परः कः अक इन उक प्रत्याहारान् जनयति। तथा च अकग्रहणं यथा अकग्रहणं यथा अकसवर्णे दीर्घ इति एकग्रहणं यथा इको जनचि उकग्रहणं यथा उगितस्य इति त्रिभ्यः आदिवर्णेभ्यः परः नकारः त्रिभ्यः आदिवर्णेभ्यः परः नकारः अक अण इन यण प्रत्याहारान् जनयति। अनग्रहणं यथा अनुदिष्टवर्णस्य चा प्रत्ययः इनग्रहणं यथा इनः खिद्ध्वं लुङ्लिटो धोङ्गात् इति जनग्रहणं यथा इको जनचि इति त्रिभ्यः आदिवर्णेभ्यः परो मकारः अमयमङ्गम प्रत्याहारान् जनयति। अमग्रहणं यथा पुमखज्यं परे इति जमग्रहणम् अजमग्रहणं यथा हलोयमांग जमिलोपः अजमग्रहणं यथा गमो ह्रस्वादेश गमोन्नित्यं चतुर्भ्यः आदिवर्णेभ्यः परश्चकारः अच इच एच ऐच प्रत्याहारान् जनयति। आच ग्रहणं यथा अचोर्हाभ्यां द्वे इच ग्रहणम् इजादेश्च गुरुमतो नृच्छः इति इच ग्रहणं वृद्धिरेच इच ग्रहणं था तो वृद्धिरादेच। तथा च चतुर्भ्यः आदिवर्णेभ्यः परः जः यम मय झय खय प्रत्याहारान् जनयति। जय ग्रहणं यथा अनुस्वारः से पर सवर्णः इति मय ग्रहणं यथा मय उयो बोबा झय ग्रहणं यथा झयो होने तरस्याम अक्षय ग्रहणं यथा पुमखज्यं परे पंचभ्यः आदिवर्णेभ्यः परः रह यर झर खर चर सर
प्रत्याहारान् जनयति। अजर्ग्रहणं यथा जरोनुनासिके नुनासिको वा इति। झरग्रहणं यथा झोरो झरि सवर्णे। अखरग्रहणं यथा खरिचेति। आचार्यग्रहणं यथा अभ्यासे चर्चो इति। एवमेव सर्ग्रहणं यथा सरोचि खड्भ्या आदि वर्णेभ्यः परः स अस हस बस झस जस वस प्रत्याहारान् जनयति। तथा च असग्रहणं यथा भो भगो घो पूर्वस्य जोषि। असग्रहणं यथा हसि च। बसग्रहणं नेद् विचिकृति इति। झसग्रहणं यथा झलां जस झसि। जसग्रहणं यथा झलां जस झसि इति। एवमेव जसग्रहणं यथा एको बसो भख झखन्तस्य धोः इति। एवमेव खड्भ्यः चतुर्भ्यः परो लोल हल बल लल झल सल प्रत्याहारान् जनयति। अलग्रहणं यथा अलोन्त्यस्य। आलग्रहणं यथा अलोन हलोनन्तरा। बलग्रहणं यथा आर्धातुकस्य डबलादेः। आर्धातुकस्य बलादेः। रलग्रहणं यथा रलोव्युपधात् धलादेः संचेति। झलग्रहणं झलां जस झसीति। एवमेव सलग्रहणं यथा सल एगोपधादनि टः अक्ष इति। परमेक चत्वारिंशत् संख्यकाका शुभादिग्रहणे तु चतुश्चत्वारिंशत् प्रत्याहाराः सन्ति। पुनः अद्य भाषितम्। तथा च पुंस्त्वेकवचनयोरेकस्य श्रोत्रत्वात् श्रयणे नो विशेष इत्याशयनाः यद्यपि इतरेतरयोगोऽपि श्रोत्रमेकवचनं वक्तुं शक्यं तथा विलिङ्गमशिक्ष्यं लोकाश्रयत्वाल्लिङ्गस्य इति तत्र तत्र वार्तिकोक्तिर्लिङ्गस्य लौकिकत्वात् व्यत्ययकल्पनमेवोचितं न तु शास्त्रीयवचनव्यत्ययकल्पनमिति भावः। पुंस्त्वेकवचनयोरेकस्य श्रोत्राश्रयणे नो विशेष इत्याशयनाः यद्यपि इति। तो व्यत्ययकल्पनमिति श्रोत्रत्वात् साक्षात् शास्त्रबाधकल्पनापेक्षया लौकिक लिङ्गबाधकल्पनस्योचितत्वादिति भावः। सदृश इत्यर्थ इति मूलकृता उपदस्य उकाराद्युच्चारणाधिकरणकाले लक्षणास्वीकारेपि तस्य कालपदेन समानाधिकरण्यान्वयानुपत्तिस्तदवस्थेवेति सदृशपर्यन्तं लक्षणाङ्गीक्रियते। आकारादुच्चारणाधिकरण काले उकारादुच्चारणाधिकरण काल सदृशत्वं संभवति इति न समानाधिकरणे नान्वयानुपत्तिः। अभेदाध्यवसाये देवदत्त सादृश्यत्वे देवदत्तेपि देवदत्त्वयम् इति वद भिन्नेपि काले मात्राकृत साम्येनाभेदादेरेपि मात्राकृत साम्ये नाभेदारोपेतु स्वोच्चारण कालो वक्ष्यते वास्तोच्चारण कालो लक्ष्यते इति मूलोक्तमेव युक्तं सादृश्य विशिष्टे लक्षणायानोपयोग इति भावः। एवमेव अर्धं च तस्यादितः अतंत्रमिति उपेयमान इत्यत्रोपसर्ग इवा विवक्षित इत्यर्थः। तत्र तस्यादित फिर सूत्रेणेति अंतोदात इत्यर्थः जसा सुप्त्वादनुदात्तत्वम् एकादेशेन एकादेश उदात्तेन इत्येकार उदात्त इति भावः। तो फिर सुने नाम तस्योदात्तत्वे शीघ्रनिघातेनेति भावः अभिमुखवाच्यव्युत्पन्नं प्रातिपदिकम् अर्वांग इति। अतः अर्धं च
तदध्वस्वमर्ध हस्वमिति कर्मधारे हस्त शब्दस्य संकेतित विषय मात्रा कालिका वर्ण परत्वेन लक्ष्यासंभव। ह्रस्वस्यार्धमित्येक देश समासे न मित्येक देश समासे च हस्वस्वरिते एवाद्य खंडस्योदात् तत्वमन्यत्रनेति लक्ष्यासिद्धि। पुनः